ओम नमः चण्डिकायै। ओम ऋषिरुवाच स्वाहा। ओम निशुम्भं निहितं दृष्ट्वा भ्रातरं प्राणशंमितं हन्यमानं बलं चैव शुम्भाकुन्दो वचा। स्वाहा। ओम बलाबले पातुष्टे त्वं मा दुर्गे करुणावह अन्यासं बलमाश्रित्य युध्यसे याति मानिनी। स्वाहा। ओम देवी उवाच। स्वाहा। ओम एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैकादृष्टमज्येव विषन्त्यो मध्यभूतया। स्वाहा। ओम ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनो जगमूढेकैवाशे तदाम्बिका। स्वाहा। ओम देवी उवाच। स्वाहा। ओम अहं विभूत्यापो भीतिः रूपेण दास्या तत्संहितं मयि केव तिष्ठाम्याजो स्थिरो भव। स्वाहा। ओम ऋषिरुवाच। स्वाहा। ओम ततः प्रवृत्ते युद्धं दिव्याः शुम्भस्य च वयो पश्यतां सर्वदेवानाम् असुराणां च दारुणां। स्वाहा। ओम षड्वर्षैः सितैः शस्त्रैः शस्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्कराम्। स्वाहा। दिव्यान्यस्त्राणि सत्सौ नुमुचे याम्यतां निगावभञ्जतानि दैत्येन्द्र।